चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शिम्भो नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलाश्रित्रिबलयत्रिरेखाभिः सार्धम् तव शरणकोणाः परिणताः त्वदीयम् सौन्दर्यम् तुहिनगिरिकन्ये तुलयितुम् कवीन्द्राः कल्पन्ते कथमपि विरञ्चित् प्रभृतयः यदा लोकौत्सुक्यात् अमरलना मनस मनसा तपो विपृष्प्रापम् अपि गिरिससायुज्य ङ्गलोके पतितमनुधावन्ति सतसः गलद्वेणीबन्धः कुचकलसविस्रस्तसि चयाः हठाद्रुट्यत्काङ्क्ष्यो विगडतु तु कोलायुवतयः चितौ षट् पञ्चाशत् हुतासे द्वादष्टिः चतुरधिकपञ्चाशदनिले दिवि द्विषष्ठि सत् मनसि च चतुष्षष्टिरिति ये मयूखास्ते शावभ्युमरितव पादाम्बुजयुगम् शरद्योत्स्ना सेर, शुद्धाम् शशयुत वरत्रासत्प्राणस्फटिकघटिका पुस्तककराम् सकृन्नत्वा नत्वा, नत्वा कथमिव सताम् सन्निदधते। मतु क्षीरद्राक्ष मधुरमधुरेणा पणितयः कवीन्द्राणाम् चेतः कमलवनबालात् परुचिं। भजन्ते ये सन्तः कचित् कतिचि तरुणामेव भवतीम् विरिञ्चि प्रेयस्याः तरुणतर श्रृङ्गार लहरी गभीराभिर्वाग्भिः विदधति सताम् रञ्जन ममी सवित्रीभिर्वाचाम् सह जननि सञ्चिन्तयति यः सकर्ता काव्यानाम् भवति महताम् भङ्गिरुचिभिः वचोभिर्वाग्देवी वदन कमला मोद मधुरै तनुच्छायाभिस्ते तरुणतरणि स्त्रीसरणिभिः दिवम् सर्वाम् मूर्वीम् अरुणि मणिमग्नाम् स्मरति यः भवन्त्रस्य तस्य त्वन हरिणसालि नयनाः सहोर्वस्याः कति न केर्वाणकणिकाः मुखम् बिन्धुम् कृत्वा कुचयुगमतस्तस्य तदथो हरार्धम् ध्यायेद्यो हरमर्षिते महिषिते मन्मदकलाम् स सद्यः सङ्क्षोभम् नयति वनिता यद्यति लघु त्रिलोकीमप्यासुभ्रमयति रवीन्द्रस्तनयुगाम् किरन्ति मङ्गेभ्यः किरणनि कुरम्बामृतरसम् हृदि माधत्ते हिमकरशिलामूर्तिमिव यः स सर्पाणां दर्पम् शमयति शकुन्ताधिफ इव ज्वरप्लिष्टान् दृष्ट्या सुखयति सुधाधारशिरय